ॐ विष्णु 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 हरि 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 ओम नमः परमात्मने श्री प्राण पुरुषोत्तमस्य विष्णु राज्ञा परवर्तमानस्य च श्री ब्रह्मणो द्वितीय प्रारब्धे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टात्रिंशत्तमे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे श्रीकेक्षेत्रे तपोवने आनन्दामि आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे श्रावणमासे शुक्लपक्षे अष्टम्यां तिथौ सोमवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चन्द्र भौम बुध गुरु शुक्र शनि एवं ग्रहागुण विशेषण विशिष्टायां सुपुण्यतिथौ मम यजमानः स्वस्थ श्रीमान् श्री मित्तल गोत्रोत्पन्नः श्री दीनानाथ सुनीता मित्तल धनबाद निवासिनः आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं तथा च सर्वमङ्गलकामना हेतवे भगवान् आनन्देश्वर शिवलिङ्गोपरि श्रावण सोमवार रुद्राभिषेक कर्मणि पूजा संकल्पं च अहं करिष्ये। ॐ जाग्रतो दूरमुदेति देवं तदुषुतश्च तथैवेति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्सङ्कल्प सिद्धिरस्तु। विष्णवे नमः विष्णवे नमः विष्णवे नमः। ॐ पयो पृथिव्यां पयो खदीपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिसः सन्तु मह्यं मा। ॐ भूर्भुवः श्री भगवती सामसदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानं ते शुद्धोदकस्नानं समर्पयामि। भगवान् सामसदाशिवाय नमो नमः। पयस्नानं ते शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानं। ॐ दधिग्रावणोऽकारिकं विष्णोरश्वशवाजिनः सुरविनोमुखाकृतप्रणायुगुङ्खितारिगत। ॐ नमः सम्भवाय मयो भवाय च नमः। शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। दधिस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। भगवान् सामसदाशिवाय नमो नमः। तदनन्तरं घृतस्नानं। ॐ घृतं विमिक्षै घृतमस्य योनि घृते सुतो घृतमस्य अनुपदमावह स्वाहा घृतं त्रिकवक्ष्यभ्यं मा। ॐ भूर्भुवः श्री भगवती सामसदाशिवाय नमः। घृतस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधं कुरु। तदनन्तरं मधुस्नानं। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वेन्नः सन्तो खदेः मधुनक्तमुतो ससो मधुमतपार्थिवगुं रजं मधुद्योरस्तु पिता। मधुस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृहीतां श्री भगवते सामसदाशिवाय नमः। तदनन्तरं शर्करास्नानं। ॐ हरिः ओं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मृवारुकमयबन्धनां मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमयबन्धनां मृत्योर्मुक्षीयमामृतात्। भूर्भुवः श्री भगवते सामसदाशिवाय नमः। शर्करास्नानं समर्पयामि। शर्करास्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानं। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसा सरस्वती तु पञ्चधा सोदेशे भवत्सरिता। ॐ भूर्भुवः श्री भगवते सामसदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। ॐ नमः सम्भवाय च मयो भवाय च नमः। शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। ॐ हरिः ओं मां गङ्गे शम्भे शिवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः श्री भगवते सामसदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। श्री सामसदाशिवार्पणमस्तु। ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः।